विष्णुपत्नीन्द्रो बृहस्पति अवतु वक्तारम् ॐ शान्ति तिष्ठस्त्वमध्वास्त्वमन्तो भद्येष्वानमाखलम् प्रपणापाणौ मामाहासिष्ठम् मयि मेधा मयि प्रजातिरिव मातरः तस्मारङ्गमवोजस्सान्तिर्दिशस्सान्तिरवान् तरदिशा सान्तिरग्निः सान्तिश्चग्रेष्ठधृते चक्षते अधिलोकापूर्वरूपरूप सन्धिः आयस्वाहजर एवं ब्रह्मचारिणः धातरायन्तु सर्वतः स्वातरिक्षो लोकः इत्यस्वा पृथिव्यन्तरिक्षं दिशावान्तरदिशा तथा तेषु वर्तेथा देशः देशपज्येष्ठम् तस्मात् सर्वौषधमुच्यते अद्भूतानि जायन्ते तान्येन वर्धन्ते यते द्विज भूताः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठाप्येष श्लवस्सजे नहि भूतानामायुः अस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मापासते प्राणमकुरुता तस्मार्तत्सुकृतमुच्यत इति यद्वै तत्सुकृत वैसः वायल्लब्ध्वानन्ति भवति माविर्विषावहै ॐ शान्ति शान्ति शान्तिः గజపుష్పమాలగా ధరించి సాంబ్రాణి పరిమళాల మధ్య అద్భుతమైనటువంటి ఘంటానాదాలతో ఆనంద కర్పూర నీరాజనాది విశేషాలు కైంకర్య పరులు పరమభక్తితో జగత్ తేజోరూపంతో ప్రకాశిస్తూ అమ్మ అదిగో వేదమంత్ర విశేషాలతో మంగళసూర్య నాదాలతో ఆశీర్వదిస్తున్నారు. తస్మాత్ర్వూత పశు